प्रमन् महेशवसानाय शूषमाङ्गूषङ्गिर्वनसेः अङ्गिरस्वल् सुवृत्तिभिस्तुवत ऋग्मियायार्चामार्कन्नरे विश्रुतायाः प्रवो महे महि नमो भरध्वमाङ्गूष्यं शवसानाय सामा येनानः पूर्वे पितरः पदज्ञाः अर्चन्तो अङ्गिरसोगाः अविन्दन् इन्द्रस्याङ्गिरसाञ्चेष्टौ विदल् सरमातनयाय धासिं बृहस्पतिर्भिनद्रिं विदद्गाः समुश्रियाभिर्पावशन्दनरा ससुष्टुभासस्तुभा सप्त विप्रैस्वरेणाः द्रिं स्वयो नवद्वैः शरण्युभिः फलिगमिन्द्रशक्रवलं रवेणदरयो दशग्वैः गृणानो अङ्गिरोभिर्दस्म विवरुषसा सूर्येण गोभिरन्धा विभूम्या अप्रथय इन्द्रसानुदिवो रज उपरमस्तभायाः तदु प्रयक्षतममस्य कर्मदस्मस्य चारुतममस्तिदं सा उपह्वरे यदुपरा अपिन्वन्मध्वर्णसो नद्याश्चतस्राः द्विता विवभ्रेसनजा सनीलेः अयास्य स्तवमानेभिरर्कैः भगो न मेने परमे व्योमन्नधारयद्रोदसी सुदंसा सनाद्दिवं परिभूमा विरूपे पुनर्भुवा युवती स्वेभिरे वै कृष्णेभिरक्तोषारुषद्भिर्वपुर्भिराचरतो अन्यान्याः सनेमि सख्यं स्वपस्य मानसूनुर्दाधारशवसा सुदंसा आमासुचिद्दधिषे पक्वमन्दः पयः कृष्णासुरुषद्रोहिणीषु सनाल् सनीलाः अवनीरवाताः व्रता रक्षन्ते अमृताः सहोभिः पुरुसहस्राजनयो न पत्नीर्दुवस्यन्ति स्वसारो अह्रयाणम् सनायुवो नमसा नभ्यो अर्कैर्वसूयवो मतयो दस्मदद्रू पतिं न पत्नीरुशतीरुशन्दं स्पृशन्ति त्वा शवसा वन्मनीषाः सना देवतवरायोगभस्तौ न क्षीयन्ते नोपदस्यन्ति दस्माः द्युमाः असि क्रतुमाः इन्द्रधीरशिक्षाशची वस्तवनशचीभिः सनायते गौतम इन्द्रनभ्यमतक्षद्ब्रह्महरियो जनायाः सुनीथाय न शवसाननोधाः प्रातर्मक्षुधिया वसुर्यगम्याल्